ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ
त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम् उर्वारुकमिनं बन्धनानां मृत्योर्मुच्यते मामृतम् ॐ त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धनम्